अधुना उपपादयिष्यन्ति। कृपया मञ्चम् आगत्य पाठयन्तु इति प्रार्थये। यत्कृपालेशमात्रेण पुरुषार्थचतुष्टयं प्राप्यते तमहं वन्दे गोविन्दं भक्तवत्सलम् अनन्तगुणसम्पन्नम् अनन्तभजनप्रियम् अनन्तरूपिणं वन्दे गुरुमानन्दरूपिणम्। प्रातःकाले अस्माभिः प्रकरणस्य विषये एव विचारः कृतः। तत्र प्रकरणं क्रियया एव विनियोजकम् इति उपसंहारः कृतः। तदनन्तरं प्रकरणं द्विविधं, महाप्रकरणम् अवान्तरप्रकरणम् इति वेदद्वयमपि उक्तम्। महाप्रकरणस्य लक्षणम् अनन्तरं क्रियाजादीनां दशपूर्णमासाङ्गत्वं महाप्रकरणात् सिद्ध्यति इत्यपि निर्णयः प्रतिपादितः। तच्च प्रकरणं अपि भवति न तु विकृतौ इत्यपि साधितः। प्रसंगात् तत्र प्रकृतिलक्षणमपि उपदिष्टम्। यत्र समग्राङ्गोपदेशः सा प्रकृतिः यथा दर्शपूर्णमासादिः इति। प्रकृतावेव आकांक्षा द्वयोः उपशमनं भवति इत्यतः प्रकरणं प्रकृतावेव भवति। इदानीं विकृतौ तु न प्रकरणं सम्भवति। विकृतौ प्रकरणं न भवति। तर्हि विकृतेः लक्षणं किम् इति उच्यते चेत्, यत्र न समग्राङ्गोपदेशः सा विकृतिः यथा सौर्यादिः। यत्र अपेक्षितानाम् अंगकलापानां बोधः उपदेशात् न सिद्ध्यति सा विकृतिः भवति। अतः विकृतेः लक्षणं ज्ञायते चेत् तत्र वैकृतं कर्म किं भवति, प्राकृतं किं भवति, कस्य प्रकृतित्वं कस्य विकृतित्वम्, एतत् सर्वं यज्ञानुष्ठानावसरे अत्यवश्यम्। यतोहि यथा उक्तं पूर्वं सर्वेपि प्रकृतयः न भवन्ति। अतः विकृतयः अपि भवन्ति। कदाचित् प्रकृतिरपि विकृतिः भवति, कदाचित् प्रकृतिरपि न भवति विकृतिरपि न भवति। अतः कर्मानुष्ठानावसरे याज्ञिकैः एतद् दृष्ट्वा एव निर्णयं कुर्वन्ति। तेषां तावत् याज्ञिकानाम् उपकारार्थं शास्त्रे एवं लक्षणादिकं निर्दिष्टमस्ति। यथा सौर्यादिः। शौर्यं चरुं निर्वपेत् इत्यनेन विहितं भवति सूर्यदेवता संबद्धा इष्टिः शौर्येष्टिः। अनन्तरं प्रायः अग्रे
कथम अत्र सौर्येष्टिः विकृतिः भवति, केन प्रमाणेन विकृतिः इति उच्यते इत्यादि विचाराः अत्रैव अग्रे आयान्ति। सः विचारं तद्विचारम् अनन्तरं पश्यामः। तत्र च यानि अपूर्वाणि अंगानि पट्यन्ते उपहोमादीनि तेषां न प्रकरणं विनियोजकम्। अर्थात तत्र च यानि अपूर्वाण्यंगानि अपूर्वाण्यंगानि इत्यस्य अर्थः केवल विकृतावेव यानि अंगानि पठितानि भवन्ति, प्रकृतितः न आयान्ति। अतिदेशशास्त्रात् प्रकृतिवत् विकृति कर्तव्या इति अतिदेशशास्त्रानुसारं यदि आगच्छति सः विचारः अन्यः। यानि अपूर्वाणि अंगानि उपहोमादीनि पट्यन्ते तेषां तावत् न प्रकरणं विनियोजकम्। विकृतौ प्रकरणस्य लक्षणम् अनुसारं तत्र आकांक्षा अभावात् किं भवति, तेषां तावत् प्रकरणात् विनियोगः इति वक्तुं न शक्यते। अनन्तरं वदति तत्र यद्यपि तेषां किं भावयेत् इत्याकांक्षा इत्यस्ति आकांक्षा, तथापि प्रधानस्य न कथं भावयेत्, कथं भावाकांक्षा अस्ति। अंगस्य तावत् किं भावयेत् इत्याकांक्षा स्यात्, किन्तु प्रधानस्य कथं भावयेत् इत्याकांक्षा नास्ति। यत्र एका एव आकांक्षा वन साइडेड उभयोपि नास्ति, परस्पर आकांक्षा नास्ति, तस्मिन् अवसरे प्रकरणं न भवति। अतः एव उच्यते अंग अंगिनोः परस्पर आकांक्षा अस्ति चेदेव प्रकरणम्। अत्र यद्यपि अंगानां तावत् किं भावयेत् इत्याकांक्षा स्यात् अस्ति, तथापि प्रधानस्य कथं भावयेत् इत्याकांक्षा नास्ति। अतः आकांक्षा अभावात् एक एव आकांक्षा अस्ति इत्यतः अत्र प्रकरणरूपं प्रमाणं प्रकरणलक्षणघटितं प्रमाणं न युज्यते। कथं भावाकांक्षा न कथं भावाकांक्षा अस्ति, प्राकृतैरेव अंगैः निराकांक्षत्वात्। प्राकृतैरेव अंगैः तत्र आकांक्षा निराकांक्षा जाता। अतः यदा एकदा आकांक्षा निराकांक्षा जाता पुनः आकांक्षा तत्र न उदेति। अतः इदानीं प्रकृतौ कानिचन अंगानि पठितानि सन्ति, तानि विकृतौ आगच्छन्ति, विकृतौ अनुष्ठानं चलति, विकृतौ अनुष्ठानानन्तरं तत्र कथं भावाकांक्षा अस्ति इति चिन्तयामः। प्राकृतैः अंगैः एव आकांक्षा शान्ता जाता, पुनः आकांक्षा न उदेति। अतः निराकांक्षत्वात् अथवा प्राकृतैः अंगैः एव क्लुप्तोपकारैः एव निराकांक्षा
जातत्वात् जातः इति कृत्वा पुनः आकांक्षा न भवति प्राकृतैरेव अंगैः निराकांक्षत्वात् इति उक्तम्। अनन्तरं न च प्राकृतानाम् अंगानाम् अत्र अपठितत्वेन अप्रत्यक्षत्वात् वैकृतानां तु पठितत्वेन प्रत्यक्षत्वात् प्रत्यक्षत्वात् तैरेव आकांक्षोपशमा इति वाच्यम्। कदाचित् एवमपि चिन्तयेयुः प्राकृतानाम् अंगानाम् अप्रत्यक्षत्वात् अत्र नास्ति खलु किमपि न पठितं केवल शौर्येष्टि शौर्यं चरन् निरूपेत् इत्यनेन तावत् शौर्येष्टि विधानं भवति। अत्र अंगानां पाठः नास्ति तथा पाठः नास्ति किमपि प्रत्यक्षत्वं नास्ति। अत्र अपठितत्वेन अप्रत्यक्षत्वात् प्रत्यक्षेण पाठः तत्र नास्ति। प्रकृतिवत् विकृति कर्तव्या इति तु अस्ति तथापि अत्र पाठः नास्ति खलु। अतः प्रत्यक्षत्वात् अप्रत्यक्षत्वात् वैकृतानां तु पठितत्वेन प्रत्यक्षत्वात् विकृतौ कदाचित् अंगानां पाठः तत्र स्यात् यत् प्रकृतौ नास्ति तादृशम् अंगं कदाचित् विकृतौ अपि पठितं स्यात्। इदानीम् उपहोमादि विचारं पश्यामः चेत् दर्शपूर्णमासेष्टि मध्ये कदाचित् न स्यात् किन्तु अत्र पठितं स्यात् विकृतौ। अतः अपूर्वाणि अंगानि यानि पठितानि इत्युक्तम्। अत्र पठितमस्ति इति कृत्वा परस्पर कदाचित् सम्बन्धः स्यात् खलु इति पठितत्वात् प्रत्यक्षत्वात् तैरेव आकांक्ष उपशमा इति न च वाच्यम्। विकृतौ अपि तत्र प्रत्यक्षपाठेन यदि अंगस्य उपलब्धिः भवति तेन अंगेन तावत् तत्र आकांक्षा उपशाम्यते। अतः अत्रापि कदाचित् प्रकरणलक्षणं संगच्छते आकांक्षा अस्ति इति कृत्वा इति कदाचित् चिन्तनं कुर्युः। तथा चिन्तनं न अपेक्षते। किमर्थं? तेषां पठितत्वेपि अक्लुप्तोपकारकत्वेन झटिति आकांक्ष उपशमने असामर्थ्यात् तेषां कदाचित् तत्र पाठः स्यात् विकृतौ अंगानां तथापि यथा प्राकृतम् अंग विकृतौ आगत्य उपकारं करोति क्लुप्तोपकारकत्वेन सिद्धत्वात् पूर्वमेव प्रकृतौ तस्य तावत् विकृतौ आगमनं सुलभं झटिति आगच्छति। अत्र तु तथा नास्ति। विकृतौ पठितस्य तावत् क्लुप्तोपकारकत्वं नास्ति। अत्रैव उपकारम् अस्माभिः कल्पनीयम्। अनेन अंगेन एवम् उपकारं भवति इत्यादिकम्। अतः क्लुप्तोपकारकत्वं कल्प्योपकारकत्वम् इति उभयं पश्यामः चेत् क्लुप्तोपकारकम् एव प्रबलम् उचितञ्च। अतः तेषां पठितत्वेपि अक्लुप्तोपकारकत्वेन झटिति आकांक्षा उपशमने असामर्थ्यात् प्राकृतानां तु क्लुप्तोपकारकत्वेन तच्छमने सामर्थ्यात् प्राकृतानां तु प्रकृतितः आगतानाम् अंगानां तु प्रकृतौ उपकारं कृत्वा ऑलरेडी पूर्वमेव क्लुप्तोपकारक। अतः तेषां तावत् विकृतौ आकांक्षा शमने
तेषां सामर्थ्यं झटिति मिलति इति कृत्वा अत्र विकृतौ यद्यपि अङ्गानां पाठः भवति तथापि तेषाम् आकाङ्क्षा अपि स्यात्, तथापि प्रकरणं तत्र प्रकरणप्रमाणेन तावत् विनियोगं वक्तुं न शक्यते। पुनः अत्र उच्यते न च अत्र तेषाम् उपस्थापकाभावः। भोः विकृतौ तावत् कथम् उपस्थापनं करोति? एतान्येव अङ्गानि अत्र विकृतौ स्वीकर्तव्यानि इति कथं तावत् उपस्थापनं भवितुम् अर्हति? उपस्थापनं कर्तुं न शक्यते खलु इति चेत् तथापि चिन्तनम् अनावश्यकम्। किमर्थम्? उपमिति लक्षणप्रमाणेन तेषाम् उपस्थितत्वात्। उपमिति लक्षणप्रमाणेन तेषाम् अङ्गानाम् उपस्थितत्वात्। कुत्र उपस्थितिः? विकृतौ। प्रकृतितः विकृतौ स्वीकर्तुम् अतिदेशं कर्तुं किं प्रमाणम् इत्युक्ते उपमानम् इति एकं प्रमाणं मीमांसकैः अङ्गीकृतमस्ति। कथम् उपमीयते? कथम् उपमानम्? उपमानस्य लक्षणं भवति सादृश्यम् अपेक्षते। असन्निकृष्टे अर्थे सादृश्यं तत्र बुद्धिम् उत्पादयति। सः विचारः प्रायः अग्रे अस्ति। अर्थात् एकं पश्यामः चेत् अन्यमपि अस्माभिः स्मर्तुं शक्यते, ज्ञातुं शक्यते। यद्यपि पूर्वं दृष्टमस्ति, तदर्थम् अत्र गवयसदृशः मदीया गौः अरण्यं गच्छति, अर्थात गृहे सः गौः पश्यति, गां गृहे अस्ति, तद् दृष्टवान्। कदाचित् अरण्यं गच्छति, तत्र गवयं पश्यति अरण्ये, किन्तु गवयं दृष्ट्वा असन्निकृष्टस्य स्वकीया गौः तस्याः स्मरणं करोति। गवयसदृशो मदीया गौः। अतः अत्र गौः अनन्तरं गवय द्वयोर्मध्ये उपमानेन सादृश्यं दृष्ट्वा सः एवं रूपेण चिन्तयति। सादृश्यज्ञानात् असन्निकृष्टे अर्थे बुद्धिमुत्पादयति उपमानम् इति मीमांसकानाम् उपमानलक्षणम्। असन्निकृष्टे अर्थे तत्र सः गवयं पश्यति, सन्निकृष्टः नास्ति। गौः अत्र गृहे दृष्टः, किन्तु तत्र गवयं स्मरति, गौः स्मरति। अतः एवं प्रकारेण उपमानं प्रमाणेन एकत्र विद्यमानस्य अन्यत्र तावत् सादृश्यात् अतिदेशमाध्यमेन अङ्गानां स्वीकृतिः भवति। तदर्थम् उच्यते कथं पूर्वमेव मया उक्तं सौर्येष्टिः विकृतौ अस्ति इति। किमर्थम् इत्युक्ते अत्र वदन्ति इदानीं सौर्यवाक्ये हि दृष्टे औषधद्रव्यकत्वेन एकदैवत्यकत्वेन च सादृश्येन
आग्नेयवाक्यम् उपमीयते। आग्नेयवाक्यम् उपमीयते। आग्नेयः कुत्र अस्ति? दर्शपूर्णमासेष्टि मध्ये अस्ति। अर्थात इष्टीनां प्रकृतिः दर्शपूर्णमासौ। फ्रेम दर्शपूर्णमासेष्टि मध्ये पौर्णमासी काले अमावास्यायां च उभयत्रापि आग्नेयेष्टिः अस्ति। अतः एतस्य ज्ञानम् अपेक्षते। एतत् सामान्य ज्ञानम्। तथा मीमांसा अध्ययन अवसरे अग्न्यादानम् अग्निहोत्रम् अनन्तरम् अग्निहोत्रं नित्यं क्रियते इति कृत्वा अनन्तरं 15 दिनेषु अनुष्ठेयं भवति एतत् दर्शपूर्णमासः। अनन्तरं चातुर्मास्यम्। एवं क्रमेण एकैकस्यापि सामान्यं ज्ञानं यज्ञतत्त्वप्रकाशः इति एकः ग्रन्थः अस्ति। प्रायः वेदभाष्ये स्यात् अत्रापि। अस्माकं विश्वविद्यालये वेदभाष्यछात्रः एवं मीमांसाछात्राणां कृतेपि अस्माभिः स्थापितम्। आधानं कथं भवति? आधानं कतिविधम्? अग्निहोत्रं कथं भवति? अग्निहोत्रार्थं द्रव्याणि कानि? आधानार्थं द्रव्याणि कानि? एवं रूपेण सामान्यज्ञानम् अपेक्षते इति कृत्वा परिचयार्थम् अस्माभिः परीक्षामध्येपि तादृशं ग्रन्थं तत्र स्थापितमस्ति। अनेन सामान्यज्ञानं किञ्चित् ज्ञानार्थम् अपेक्षते। अतः अत्र आग्नेय इष्टिः पौर्णमासी काले अस्ति अथवा अमावास्यायाम् अस्ति इति चिन्तयामः। ततः इदानीं सौर्येष्टि मध्ये विकृतौ अतिदेशः भवति। केन प्रमाणेन इत्युक्ते उपमानप्रमाणेन। तर्हि सादृश्यं किं द्वयोः? सादृश्यं विना अतिदेशः न सिद्ध्यति। अतः सादृश्यं यदि चिन्तयामः तत्र सौर्यवाक्यैः किं दृष्टम्? औषधद्रव्यकत्वम्। औषधद्रव्यं सामान्यरूपेण औषधद्रव्यम् इति वदामः चेत् व्रीहि यवा इत्यादीनि द्रव्याणि। सान्नायद्रव्यम् इति वदामः चेत् पयः अनन्तरं दधि इत्यादीनि। पशुद्रव्यं तु वपा इत्यादीनि। अतः अत्र द्रव्यसादृश्यम् औषधद्रव्यम्। तत्र किमस्ति? यदाग्नेयो अष्टाकपालो अमावास्यायां पूर्णमास्यां च च्युतो भवति इत्यनेन वाक्येन आग्नेयेष्टेः उत्पत्तिवाक्यम्। अग्निदेवता अनन्तरं पुरोडाश अष्टाकपाल पुरोडाशद्रव्यम्। पुरोडाशद्रव्यं केन निर्मीयते? व्रीहि अनन्तरम् अवहननं तण्डुलनिष्पत्तिः अनन्तरं पेषणं भर्जनम् इत्यादि प्रकारेण एवं क्रमेण निर्माणं भवति। कपाल पात्रे तावत् तस्य पाकादिकं क्रियते। अग्निदेवताम् उद्दिश्य इष्टिः अनुष्ठीयते। तत्र अग्निदेवता अस्ति। अत्र किमस्ति? सौर्यं चरुं निर्वपेत्। निर्वाप चरोः निर्वापः भवति। चरुः केन? तण्डुलात् चरुः। अतः सादृश्यस्य चिन्तनम् अस्माभिः क्रियते चेत् अत्र मिलति। तत्र अग्निदेवता अत्र
सूर्यदेवता तत्र तद्धितेन देवताबोधः अस्ति अग्नि अत्रापि सौर्यं तत्र द्रव्यं पुरोडाशम् अत्र द्रव्यं चरु अनन्तरं तत्र निर्वापः भवति हविर्निर्वापः इष्टि इष्टि निर्वापचोदनाचोदितत्वम् इष्टिः इति निरुक्त मध्ये उच्यते इष्टेः निर्वचनं तत्रापि हविर्निर्वापः क्रियते अत्रापि निर्वपामि निर्वापः क्रियते अर्थात सौर्यवाक्ये हि औषधद्रव्यकत्वेन देवत्यकत्वेन च सादृश्येन आग्नेयवाक्यम् उपमीयते अतः आग्नेयवत् सौर्यस्य अनुष्ठानं कर्तव्यम् सौर्यस्य तावत् आग्नेयेष्टिः सौर्येष्टि विधानम् आग्नेयवत् भवति अतः आग्नेयेष्टि मध्ये यानि अंगानि पठितानि सन्ति तानि चोदकात् अर्थात अतिदेश शास्त्रात् विकृतौ सौर्येष्टि मध्ये आगच्छति कदाचित् द्विदेवताकत्वं स्यात् अत्र ऐन्द्राग्रं मेकाशकपालं निर्वपेत् इति वदामः तदा आग्नेयात् भवति वा अतिदेशः केन भवति द्विदेवता पुरोडाशद्रव्यं तु अस्ति तस्मिन् समये इन्द्रदेवतातः भवति वा किन्तु तत्र ऐन्द्रं दधिः ऐन्द्रं पयः इति अस्ति अग्निशोमीय पुरोडाशयागः अस्ति पौर्णमासी काले विहितः अग्निसोम देवताकः पुरोडाशयागः ततः अतिदेश अतः एतद् द्रष्टव्यम् एकदेवता औषधप्रकृतिकत्वं तद्धितेन देवताबोधः निर्वापशब्दघटितत्वम् एतत् सर्वम् एकत्र ओके सौर्ये किन्तु एवमेव इष्टीनां तु अनन्तत्वम् अस्ति इष्टीनां संख्यायां यथा इदानीं लोकेपि नानाविधाः पूजाः भवन्ति तादृशाः तत्र इष्टयः अपि भवन्ति अतः इष्टीनां तावत् यदा अनुष्ठानार्थं चिन्त्यते तदा सम्यक् ज्ञातव्यम् अतः इदानीम् एवमेव एकदेवताकत्वं भवति आज्यं द्रव्यं भवति तत्र पुनः एवं सन्देहः इदानीं दर्शपूर्णमासेष्टिः सर्वासाम् इष्टीनां प्रकृतिः इति किमर्थम् उक्तम् इत्यपि चिन्तनीयं यतोहि तत्र विभिन्नार्थत्वम् अस्ति एवं वैशिष्ट्यम् अन्यत्र न मिलति बहूनां तत् मॉडल करणापेक्षया एकमेव मॉडल क्रियते चेत् सर्वेषाम् आज्यं तावत् द्रव्यं देवता अस्ति अथवा सान्नाय द्रव्यम् एवं देवता अस्ति अथवा एकदेवता पुरोडाशद्रव्यम् अथवा द्विदेवता पुरोडाशद्रव्यम् एवं प्रकारेण नाना इष्टीनाम् उपयोगार्थम् अपेक्षितानाम् अंगानाम् उपदेशात् प्राप्तिः दर्शपूर्णमासेष्टि मध्ये अस्ति इति कृत्वैव सर्वासाम् इष्टीनां प्रकृतिः दर्शपूर्णमासौ इति वदामः नो चेत् एकस्य भिन्नं भिन्नं कल्पनं भिन्ना भिन्ना प्रकृतिः स्यात् तथा स्वीक्रियते चेत् अनुष्ठानमपि कष्टकरम् अतः एवं रूपेण निर्देशः तत्र कृतः अस्ति अतः तस्मिंश्च उपमिते तेन तदर्थो ज्ञायते एवं उपमानप्रमाणेन आग्नेय
इष्टिसम्बद्धाः धर्माः सर्वेपि विकृतौ अतिदिष्टाः भवन्ति, अतिदेशात् प्राप्तुं शक्यते इति एवं रूपेण तत्र निर्णयः कृतः। सा त्र्यंशा भावना अत्रापि भावना अस्ति। अंशत्रयोपेत किं भावेत्? शौर्यं चरं निर्वपेत् ब्रह्मवर्चसकामः इत्यत्र ब्रह्मवर्चसरूपं फलं भावयेत्। केन भावयेत्? शौर्ययागे, शौर्येष्टि द्वारा। कथं भावयेत्? एवं प्रयाजादिभिः उपकृतैः अङ्गैः शौर्यम् अनुष्ठानं कृत्वा तेन तावत् ब्रह्मवर्चसरूपं फलं भावयेत् इति अत्रापि अंश एवं त्र्यंशा भावना विद्यते। तत्र शौर्यवाक्ये भावनायाः भाव्यकरणयोः सत्वात्। शौर्यवाक्ये किमस्ति? भाव्यं किम् इति अस्ति। शौर्यं चरं निरूपयेत् इत्यत्र ब्रह्मवर्चसकामः, ब्रह्मवर्चसरूपं फलं तावत् भाव्यं साध्यं किमस्ति तस्य तावत् विधानमस्ति। साधनमपि विधानमस्ति, साधनस्यापि विधानमस्ति। शौर्येष्टिद्वारा इत्यपि ज्ञायते। तत्वात् इति कर्तव्यताकाङ्क्षायाम् उपकारपृष्ठभावेन आग्नेय इति कर्तव्यता अतिदिश्यते। उपकारकाकाङ्क्षा एव तत्र अस्ति, अपेक्षितः अस्ति। कथम् इति पुनः तत्र प्रश्नः जातः विकृतौ। शौर्येण ब्रह्मवर्चसरूपं फलं भावयेत् इति तु उक्तं, कथम् इत्यत्र प्रश्नस्य उत्तरं तावत् प्रकृति यज्ञं दृष्ट्वा प्रकृतितः विकृतौ अङ्गानां सर्वेषाम् अङ्गानां तावत् तत्र प्राप्य अनन्तरं तावत् अनुष्ठानेन एवं भावयितुम् एवं भवितुम् एवं कर्तुं प्राप्तुं शक्यते इति उक्तं। शौर्ययागेन ब्रह्मवर्चसं भावयेत् आग्नेयवद् उपकृत्य। अत्रैव लिखितमस्ति। शौर्ययागेन ब्रह्मवर्चसं भावयेत्। कथम् इत्युक्ते आग्नेयवत् उपकृत्य। आग्नेययागे यथा उपकारः अङ्गैः कृतः तेव तेषामेव अङ्गानां विकृतावपि स्वीकृत्य विकृतावपि उपकारः प्राप्तव्यः। आग्नेयवत् शौर्यस्य अनुष्ठानं। तथा च तयैव आकाङ्क्षा उपशमात् न विकृतेः प्रकरणमस्ति। अतः विकृतौ तावत् प्रकृतौ पठितानाम् अङ्गानाम् उपदेशात् सिद्धिः भवति, तेन उपकारोऽपि सिद्ध्यति। कथं भावाकाङ्क्षा पूर्णं भवति, शाम्यति, शमनं भवति इत्यतः अत्र विकृतौ न प्रकरणं, प्रकरणात् विनियोगः, प्रकरणं प्रमाणं विकृतौ अनुष्ठानावसरे न भवति इति कृत्वा अनन्तरं सर्वत्र भवतु विकृतौ अपि प्रकरणं भवतु इति वदामः कदाचित्। तदा प्रकृति विकृति द्वयोः भेदः एव न अपेक्षितः। सर्वेषामपि प्रकृतित्वमेव भवति। विकृतिः इति किमर्थम् उच्यते? तत्र अङ्गानाम् उपदेशात् प्राप्तिः नास्ति इति कृत्वा खलु। अतः प्रकृतिविकृत्योः भेदः अनेनैव स्पष्टः। इयं प्रकृति इयं विकृति इति निर्देशः तदर्थमेव कृतः। नो चेत् अतिदेशषट्कं न अपेक्षते स्म मीमांसाशास्त्रे। अतिदेश, ऊहा, बाधा, तंत्र, प्रसंग इत्यादि अध्यायः एव न अपेक्षिताः। यतोहि सर्वत्र उपदेशेनैव अङ्गप्राप्तिः भवति इति कृत्वा साक्षात् विनियोगः सिद्ध्यते। अतः एवं प्रकारेण तैरेव आकाङ्क्षा उपशमात् न विकृतेः प्रकरणम् अस्ति। किन्तु कथं विनियोगः?
उपहोमादीनां तु विनियोगः अस्ति, किं भावयेत् इत्याकाङ्क्षा अपि अस्ति खलु, एका एव आकाङ्क्षा अस्ति। कथं भावाकाङ्क्षा यद्यपि यागस्य नास्ति, कथं भावाकाङ्क्षा पूर्णं प्राकृतैः अङ्गैः एव जातः, तथापि विकृतौ पठितस्य किं भावयेत् इत्याकाङ्क्षा कदा अस्ति खलु, तस्य कथम् अन्वयं वदन्ति इत्युक्ते तत्र अन्यतराकाङ्क्षारूपस्थानादेव च अपूर्वाङ्गग्रहणम्, तेषां तावत् विकृत्यर्थत्वं केवलम् अपूर्वार्थम्, तथा अनुष्ठानेन तथा पठितानाम् अनुष्ठानेन अपूर्वसिद्धिः भवति। अपूर्वार्थत्वं तेषां व्यर्थं नास्ति, तस्य अनुष्ठानं तु विहितमेव। अरे एतत् नागतं ततः प्रकृतौ एतत् नास्ति, अत्र पुनः अनुष्ठानम् अपेक्षितं वा इति चिन्तयामः चेत् कदाचित् एवं रूपेण चिन्तनं भवति चेत् तत्र चिन्तनीयं नास्ति। तस्य अननुष्ठाने पुनः सौर्येष्टिवैकल्यं भवति, अथवा विकृतौ पठितस्यापि अनुष्ठानस्य अपेक्षा भवति। तत्तु प्रकरणप्रमाणेन नास्ति, प्रमाणान्तरेण स्थानरूपप्रमाणेन अन्यतर आकाङ्क्षारूप स्थानादेव तस्य ग्रहणम् इति कृत्वा अत्र समाधानं यच्छन्ति। पुनः प्रश्नादिकम् अत्र अग्रे वर्तते। न च प्राकृताङ्गग्रहणमेव विकृतौ प्रकरणात् किं न स्यात् इति वाच्यम्। तेषामपि प्रकृत्युपकारकतया आकाङ्क्ष उपशमात्। प्राकृताङ्गानामेव विकृतौ किं न स्यात्, यथा मया पृष्टम् इदानीं तथैव विकृतौ एव प्रकरणात् प्राकृताङ्गानां यदा प्रत्यक्षपाठः नास्ति चेदपि अप्रत्यक्षरूपत्वेन प्रकृतौ उपकृताः क्लुप्तोपकारकाः सन्ति खलु, तेषाम् अत्र विकृतौ स्वीक्रियते चेत् तत्र का चिन्ता, प्रकरणमेव भवतु, अत्रापि किं भावयेत् इत्याकाङ्क्षा भवति, अनन्तरं कथं भावयेत् इत्याकाङ्क्षा अपि भवति। उभयाकाङ्क्षरूपं प्रमाणं प्रकरणं भवति खलु इति उच्यते चेत् इति स्यादिति न च वाच्यम्। एवं रूपेण न वदन्तु। कारणं किं, तेषामपि प्रकृत्युपकारकतया आकाङ्क्ष उपशमात्। विकृतौ पठितानां प्राप्तानाम् आकाङ्क्षा वास्तविकरूपेण प्रकृतावेव समाप्ता, तेषाम् आकाङ्क्षा निराकाङ्क्षा जाता। सत्यं तत्र दर्शपूर्णमासेष्टि मध्ये आग्नेयागं यागोपकारं कृत्वा प्रयाजाद्यङ्गानाम् उपकारं तावत् तत्र प्राप्तम्, आकाङ्क्षा आसीत् तस्यापि शमनं जातम्। अत्र पुनः आकाङ्क्षा तथा नास्ति, उपकार तेषां प्रकृत्युपकारकतया प्रकृतावेव आग्नेयादि उपकारकतया आकाङ्क्षा उपशमनं जाता इत्यतः अत्र तथा आकाङ्क्षा न उद्भवति इति कृत्वा अत्र एक एव आकाङ्क्षा। सत्यं कथं भावाकाङ्क्षा पूर्णं तत्र कृतं, पुनः अत्र आकाङ्क्षा तथा नास्ति इति कृत्वा तथा भवितुं न शक्यते इति वदन्ति। अनन्तरं ननु प्राकृतानाम् अङ्गानाम् आकाङ्क्षा अभावे तेषां विकृतौ सम्बन्धः केवलं स्थानात् स्यात्। ननु आक्षेपः, प्राकृतानाम् अङ्गानाम् आकाङ्क्षा अभावे तेषाम् आकाङ्क्षा नास्ति, सत्यं प्रकृतावेव उपकारः जातः, आकाङ्क्षा अभावे तेषां विकृतौ सम्बन्धः सौर्येष्टि मध्ये प्रयाजादीनां सम्बन्धः केवलं स्थानात् स्यात्, अर्थात् प्रमाणान्तरेण वक्तव्यं भवति, स्थानात् वक्तव्यं भवति।
अपूर्वाणान्तु आकांक्षा सत्वात् विकृतेः अपि आकांक्षावत्वात् तेषां तत्सम्बन्धः प्रकरणात् स्यात्। एतत्तु ओके भवद्भिः यदुक्तं तथा अङ्गीकुर्मः। अपूर्वाणाम् इत्युक्ते कदाचित् तत्र उपहोमादीनाम् अस्ति खलु, तेषां तु किं भावयति इति आकांक्षा अस्ति खलु। उल्टा करोति इदानीम्। उपहोमादीनाम् अस्माभिः किम् उच्यते, अन्यतराकाङ्क्षारूपेण प्रमाणेन स्थानात् वक्तव्यम् इति पूर्वम् उक्तम्। इदानीम् एते किं वदन्ति, अपूर्वाणाम् अङ्गानाम्, केवल विकृतावेव पठितानाम् अङ्गानां, प्रकृतितः नागतानाम् अङ्गानां विकृतौ आकांक्षा अस्ति खलु, किं भावयति इत्याकांक्षा अस्ति। सौर्येष्टि तत्र कथं भावयति इत्याकांक्षा अपि अस्ति। भवतु, उभयाकांक्षारूपं प्रमाणं तत्र भवति। सम्बन्धः प्रकरणात् स्यात् इति। प्रकरणञ्च स्थानात् झटिति विनियोजकम् इत्यपूर्वाणामेव प्रथमसम्बन्धः स्यात् न प्रकृतानाम् इति। एते प्रकरणञ्च एते पुनः वदन्ति, प्रकरणस्य तु स्थानमपेक्षया भवद्भिः स्थानात् तत्र विनियोगम् उक्तमस्ति, तदपेक्षया प्रकरणात् उच्यते चेत् झटिति विनियोजकत्वमपि सिद्ध्यति। अतः अपूर्वाणां सम्बन्धः प्रथमं तावत् भवतु, अनन्तरं प्राकृतानां भवतु। प्राकृतानाम् अपेक्षया विद्यमानं प्रत्यक्षं पाठम् अङ्गं यदस्ति तेनैव तावत् आकांक्षा अपि सिद्ध्यति इति कृत्वा अत्र एवं रूपेण कर्तुं शक्यते वा इति विचारः कृतः। अर्थात् विकृतौ प्रकरणञ्च स्थानात् झटिति विनियोजकम् इति अपूर्वाणामेव प्रथमं सम्बन्धः भवतु, अनन्तरं न प्राकृतानाम् अपेक्षया अपूर्वाणामेव सम्बन्धः भवति चेत् प्रकरणादेव विनियोगः भवितुं शक्यते इति एते अभिप्रयन्ति। तत्र उच्यते सत्यं प्रकरणं झटिति विनियोजकं, तत्र सन्देहः नास्ति। स्थानमपेक्षीय प्रकरणस्य तावत् प्राबल्यम् अग्रे निरूप्यते। अतः सत्यं प्रकरणं झटिति विनियोजकं भवति। तथापि प्रमाणबलाबलात् प्रमेयबलाबलस्य ज्यायस्त्वात् उक्तविधयोपस्थितानां प्राकृतानामेव सम्बन्धो युक्तः स्यात्। प्रमाणबलाबलापेक्षया प्रमेयबलाबलस्य प्राबल्यम् इति एकः न्यायः। सः न्यायः प्रथमाध्याये आगच्छति। शिष्ट अकोपाधिकरणमिति एकम् अधिकरणं भवति। तत्र आचान्तेन कर्म कर्तव्यम् इति, अर्थात मध्ये आचमनं न कर्तव्यम् इत्यर्थः। वेदवाक्यं वदति वेदं कृत्वा वेदं करोति, वेदिं करोति इति। वेदम् इत्युक्ते दर्भमुष्टिविशेष। वेदिं कर्तव्यं। वेदी इत्युक्ते आहवनीय गार्हपत्योः अन्तराले निखाता चतुरङ्गला खाता भूमि। अत्र विहितमस्ति खलु, इतः आरभ्य वेदी आहवनीय गार्हपत्योः मध्ये। तत्र पात्राणाम् आसादनं, प्रस्तराणां तत्र संस्थापनं, एतत् सर्वं क्रियते। वेदं कृत्वा वेदिं करोति इति वेदवाक्यं वदति, अर्थात् वेदकरणानन्तरं वेदीकरणम् इति।
इदानीं कदाचित् अत्र क्रमः अस्ति, सत्यं, पदार्थक्रमः। क्षुते आचमेत्, यदि क्षुद् आयाति मध्ये आचमनं कृतवान्, किं भवति? भङ्गः भवति वा क्रमस्य? क्षुद् यद् भवति तत् पदार्थधर्म, पदार्थः भवति। क्रमः भवति पदार्थधर्म, पदार्थः नास्ति। अतः पदार्थ एवं पदार्थधर्म द्वयोर्विरोधे पदार्थस्यैव प्राबल्यम् इति कृत्वा अत्र क्षुत् निमित्तं यदि आचमनं करोति चेदपि दोषः नास्ति। शिष्टाः अकुपिताः भवन्ति, न कुपिताः भवन्ति। शिष्ट अकोपादिकरणमिति तत्र आगतमस्ति। एवमेव अन्यत्रापि आगतं स्यात्। अत्रापि तथापि प्रमाणबलाबलात् प्रमेयबलाबलस्य ज्यायस्त्वात् उक्तविधया उपस्थितानां प्राकृतानामेव सम्बन्धः युक्तः स्यात्। प्राकृतानां सम्बन्धः विकृतौ प्रथमम् उपस्थितः भवति इति कृत्वा किं भवति? विकृतौ सर्वप्रथमं प्रकृतौ उपदिष्टाः पदार्थाः तेषां पदार्थानां धर्म विशेषः यः भवति तेषामेव तत्र तावत् विकृतौ प्राप्तव्यं, प्रथमं प्राप्तव्यं, तेषामेव बलीयस्त्वं भवति। अत्र विहितं यदस्ति तेन सह तावत् तेन तावत् कल्पनम् अपेक्षया पूर्वमेव क्लुप्तं यदस्ति, उपकारं कृतं यदस्ति, उपकारकत्वेन विहितं यदस्ति तस्य ग्रहणमेव अत्र उचितम् इति निरूपणम् एते कुर्वन्ति। कारणं तावत् क्लुप्तोपकारकत्वात्। तदेव पुनः उच्यते तेषाम् उपकारस्य तावत् पूर्वमेव उपकारं पूर्वमेव सिद्धत्वात्, उपकारः पूर्वमेव सिद्धः तेषाम् अङ्गानाम्। अतः तादृशानामेव प्रथमम् अत्र विकृतौ ग्रहणम् उचितम् इत्यतः अनन्तरं न वैकृतानां कल्प्योपकारकत्वात्। अत्र उपकारं तावत् कल्पनीयं भवति। अतः मया उक्तं क्लुप्तकल्प्ययोर्मध्ये क्लुप्तमेव प्रबलम्। तेषां तावत् सिद्धरूपत्वात्, पूर्वमेव सिद्धत्वात्। अतः विकृतेश्च उपकारक पदार्थाकांक्षा, विकृतेश्च उपकारक पदार्थाकांक्षा न पदार्थमात्रेण इति युक्तः प्रथमं प्राकृतांग संबंधः। प्राकृतांग इत्यनेन तावत् अत्र विद्यमान अपूर्वत्वेन यस्य विधानं भवति उपहोमादीनां तेषां तावत् प्राकृतशब्देनापि अभिधानं कृतमस्ति। अपूर्वाणि अंगानि यानि सन्ति उपहोमादीनि तेषां संबंधम् अपेक्षया प्रकृतौ पठितस्य विकृतौ तावत् अतिदेशात् प्राप्तिः एव उचितः योग्यः इति निर्णयः क्रियते। अतः एवं प्रकारेण निरूपणं कृत्वा ततश्च न विकृतौ प्रकरणं विनियोजकम्। विकृतौ प्रकरणं तावत् विनियोजकं न भवति। विनियोगप्रमाणेषु केवल प्रकृतावेव प्रकरणात् विनियोगः सिद्ध्यति इति उपसंहारः कृतः। न केवलं तत्र पुनः अग्रे तस्यापि अपवादः उच्यते।
इदानीं किं जातं? विकृतौ प्रकरणं न भवति। विकृतौ स्थानादेव तावत् अङ्गत्वं वक्तुं शक्यते। प्रकृतौ पठितानि अङ्गानि विकृतौ अतिदेशात् एवं उपमानादि प्रमाणेन अतिदेशात् सिद्ध्यति इति कृत्वा क्लुप्तोपकारकत्वात् पुनः कथं वा वाकांक्षा विकृतौ विद्यमानस्य न भवति इति कृत्वा एक एव आकांक्षा कदाचित् तत्र स्यात्, अतः आकांक्षा अस्ति इति कृत्वा उभयाकांक्षा नास्ति इति कृत्वा प्रकरणं न युज्यते, न भवति इत्यादिकं विचारितम्। इदानीं तस्य अपवादरूपेण अत्र अन्यः विचारः अपि उपस्थापितः। कथं? यत्तु विकृतौ प्राकृताङ्गानुवादेन विधीयते, यथा औदुम्बरो यूपो भवति इति यूपानुवादेन औदुम्बरत्वं तत्प्रकरणात् गृह्यते। अतः एव एवं क्लेशः। पूर्वं वदामः न भवति इति, इदानीं वदामः अस्ति भवति इति। एवमेव शास्त्रीयचिन्ता भवति। कदाचित् एतत् सर्वं नोट् करणीयं। तदा किं भवति? अत्र भवति इति उक्तम्, अत्र न भवति इति उच्यते। शास्त्रार्थचर्चायाम् एवमेव चलति। तदेव स्वारस्यम् अत्र शास्त्रे। इदानीं किञ्चिदेव हिण्ट् भवति तत्र, अन्यत् किमपि अधिकं नास्ति, किन्तु हिण्ट् जानाति चेत् तत्र वक्तुं शक्नोति। किमपि एकं कारणं स्यात्। अतः यत्तु विकृतौ प्राकृताङ्ग अनुवादेन विधीयते, यथा औदुम्बरो यूपो भवति इति यूपम् अनूद्य औदुम्बरत्वं विधीयते, तत्र तावत् प्रकरणं भवति, प्रकरणात् ग्रहणं भवति। कुत्र वाक्यं कुत्र अस्ति इत्युक्ते औदुम्बरो यूपो भवति, उदुम्बर वृक्षीय काष्ठनिर्मितः सोमापोष्टं त्रेतमालभेत पशुकामः इति वाक्यविहित काम्यपशुयागसन्निधौ श्रुतम्। काम्यपशुयागसन्निधौ औदुम्बरकाष्ठनिर्मित यूपः। यूपः इति कथयामः चेत् सामान्यरूपेण यूपः पशुसम्बद्धः भवति। यतोहि पशोः बन्धनार्थं यूपस्य अपेक्षा भवति। सः यूपः वृक्षात् निर्मितः, वृक्षकाष्ठविशेषः। इदानीं किम् अत्र उक्तमस्ति? यूपानुवादेन औदुम्बरत्वविधानं यत्र विकृतौ भवति तत्र किं कर्तव्यं? तत्रापि न भवति इति वक्तव्यम् इदानीं, यतोहि विकृतौ प्रकरणं न भवति इति निरूपितम्। तदेव सरण्या, तथा सरण्या पश्यामः चेत् विकृतिः अस्ति, अत्र कथं विधानं? पुनः भवद्भिः अन्यतराकाङ्क्षारूप स्थानादेव वक्तव्यं खलु इति वदामः चेत् तथा भवति वा इति चेत् ते तदेव वदन्ति, ननु न तत् प्रकरणात् गृह्यते अक्रियार्थत्वात्। सत्यं पूर्वम् अस्माभिः निरूपितं, प्रकरणं कुत्र भवति इत्युक्ते क्रियया एव भवति इति उक्तम्। स्टेट्मेंट मिस्टेक् जातं तत्र, सत्यं क्रियया एव भवति इति उक्तम्। अनन्तरं द्वितीयं पुनः एकं स्टेट्मेंट् दत्तं, प्रकरणं विकृतौ न भवति इति। इदानीं पुनः इदानीं चिन्तनीयमस्ति, अक्रियार्थत्वात् तत् प्रकरणात् ग्रहीतुं न शक्यते।
क्रियया एव प्रकरणग्राह्यत्वादिति चेत् क्रियया एव प्रकरणग्राह्यत्वात् क्रियया एव प्रकरणं गृह्यते इति अस्माभिः निरूपितमस्ति। अतः अत्र प्रकरणं न भवति इति उच्यते चेत् अत्रापि एते वदन्ति तथापि तु तावद् विधीयमानस्य औदुम्बरत्वस्य अस्त्येव आकाङ्क्षा किं भावयेत् इति। अत्र औदुम्बरस्य आकाङ्क्षा यतोहि विधानम् अस्ति इत्यतः यूप अनुवादेन औदुम्बरत्वं विधीयते इति बोधितत्वात् विकृतौ विधानमस्ति इत्यतः अस्य आकाङ्क्षा कदाचित् अस्त्येव। यदि आकाङ्क्षा पूर्वं यथा आसीत् तथा नास्ति अत्र अस्य विधानं साक्षात् कृतमस्ति इति कृत्वा अस्य आकाङ्क्षा किं भावयेत् इत्याकाङ्क्षा अवश्यम् अस्ति। यूपानुवादेन तस्य विधीयमानत्वात् यूपस्य च अदृष्टरूपत्वात् तेनैव औदुम्बरस्य नैराकाङ्क्ष्यम्। इदानीं न च यूपानुवादेन तस्य विधीयमानत्वात् यूपानुवादेन तस्य इत्युक्ते औदुम्बरत्वस्य विधीयमानत्वात् यूपस्य च अदृष्टरूपत्वात् तेनैव औदुम्बरत्वस्य नैराकाङ्क्ष्यम्। यूपानुवादेन विहितमस्ति तत्तु अदृष्टरूपत्वम् अदृष्टरूपत्वात् तत्र आकाङ्क्षा नास्ति खलु। किं भावयेत् इत्याकाङ्क्षा नास्ति औदुम्बरत्वस्य किं भावयेत् इति। यूपस्य अनुवादेन विधीयमानत्वात् यूपस्य तु अदृष्टार्थत्वात् अदृष्टरूपं फलं तत्र लब्धमस्ति अदृष्टार्थत्वम् इति। अतः नैराकाङ्क्षा जाता इति न च वाच्यम्। एवं न कथयतु। आकाङ्क्षा अस्ति इत्यत्र दृढम् इदानीं पुनः अग्रे। यतोहि यूपस्य तावत् अदृष्टार्थत्वमेव नास्ति दृष्टार्थत्वमपि निरूप्यते। दृष्टसंस्काराः भवन्ति न केवलम् अदृष्टार्थत्वम्। अदृष्टार्थत्वम् इति स्वीकारे प्रतिनिधिस्वीकारं कर्तुं न शक्यते। इदानीम् औदुम्बरं विहितम् औदुम्बरस्य स्थाने काष्ठान्तरं स्वीकर्तुं न शक्यते अदृष्टार्थत्वम् इति स्वीकारे। तदेव अग्रे प्रायः वदति। अतः आवहनीयेन आदानस्यापि आदानस्य इति वाच्यम्। आहवनीयेन आहवनीयेन वा आहवनीयेनैव आदानस्य। आहवनीयं कृतमस्ति चेत् आधानमपि सिद्धं भवति खलु इतिवत् अत्रापि यूपस्यैव अदृष्टार्थत्वं वक्तमस्ति इति कृत्वा यूपमुद्दिश्य विधीयमानम् औदुम्बरत्वमपि सिद्धं भवति खलु इति चेत् तथा नास्ति। यूपस्य केवल अदृष्टरूपत्व अभावात् केवल अदृष्टरूपत्वम् इति वदामः चेत् भवद्भिः यदुक्तं भवतु किञ्चित् अङ्गीकर्तुं शक्यते। किन्तु यूपस्य केवल अदृष्टरूपत्वं नास्ति। तस्य हि तद्रूपत्वे कदिरत्वादिकं केवल अदृष्टार्थं स्यात्। कादिरत्वं यदि एकत्र भवद्भिः अदृष्टार्थत्वम् औदुम्बरत्वं यूपमुद्दिश्य विधीयमानम् औदुम्बरत्वम् अदृष्टार्थत्वम् इत्यङ्गीक्रियते तर्हि खादिरो यूपो भवति इत्यादिषु खादिर यूपान्तराणि अपि सम्भवन्ति। तेषामपि अदृष्टार्थत्वापत्तिः
अदृष्टार्थत्वं वक्तव्यं भवति, न च तत् संभवति। एवं रूपेण भवितुं न शक्यते। तथा सति कदिराभावे प्रतिनिधित्वेन कदरोपदानं न स्यात्। तत्र कारणं किम् इत्युक्ते कदाचित् कदिरं न लभ्यते, तस्मिन् समये कदरम् इत्युक्ते श्वेतकदिरः। कदर इत्यस्य अल्पप्राणककार कदर इति। तथा सति कदिराभावे अभावे प्रतिनिधित्वेन कदरोपदानं न स्यात्। अदृष्टार्थस्य प्रतिनिध्यभावात् अदृष्टार्थस्य प्रतिनिधित्वं नास्ति। अस्माभिः प्रतिनिधिरूपेण अपि स्वीक्रियते खलु। इदानीं कदाचित् सोमः नास्ति, अनुष्ठानावसरे सोमद्रव्यं न लब्धं, तत्र पूतिकान् अपि शृणुयात् उच्यते। एवं प्रकारेण प्रतिनिधि द्रव्याणि अपि भवन्ति। तत्तु अदृष्टार्थत्वम् इति फिक्स् कृतमस्ति चेत् अनेनैव कर्तव्यं। तत्र द्रव्यान्तरम् उपयोगं कर्तुं न शक्यते। यतोहि द्रव्यान्तरेण अदृष्टार्थत्वं यत् फलं यदुक्तमस्ति तन्न सिद्ध्यति। तथा कंडीशन स्थाप्यते चेत् प्रतिनिधि स्वीकारः न उचितः, न योग्यः, न भवितुम् अर्हति। तेन आगन्तव्यम् इति उच्यते चेत् सः एव आगन्तव्यः। इदानीं तस्य प्रतिनिधिरूपेण अन्यः आगन्तुं न शक्यते। कंडीशन तथा स्थापितम्। अतः अदृष्टार्थस्य प्रतिनिध्यभावात् न हि कतिरजन्यम् अदृष्टं कदरेण क्रियता इत्यत्र प्रमाणमस्ति। बहु सुलभमस्ति एतत्। सत्यं पठनेन एवमेव पठनीयं। वारद्वयं वारत्रयं मयापि विशिष्य इदानीमेव अधिकं पठितं। यदा पाठनावसरे मया न पठितं। वास्तविकरूपेण वदामः चेत् इदानीं पाठयितुमेव अधिकं किञ्चित् दृष्टं कथम् अस्ति इति। सत्यं वक्तव्यं खलु। अतः किन्तु स्वारस्यम् अस्ति इति अनेन ज्ञायते। अस्तु। न हि खदिरजन्यम् अदृष्टं कदरेण क्रियत। इतोपि यत्र व्याख्यानानि सन्ति, मया व्याख्यानविषये अधिकं न गतं। यतोहि व्याख्यानम् उद्दिश्य अस्माभिः चिन्तनं क्रियते चेत् प्रायः प्याराग्राफ् मध्ये एव 1 घण्टा भविष्यति। तत्तु सामान्य आपाततः विचारः। सत्यं। यतोहि एकस्यैव न्यायप्रकाशग्रन्थस्य व्याख्यानानि बहूनि उपलभ्यन्ते। एकं पश्यामः चेत् अन्यथा एव तेषां व्याख्यानं मिलति। हिंदी भाषायामपि व्याख्यानं मिलति, विवरणं मिलति। अतः एकं दृष्ट्वा एव एवं चिन्ता, अनेकं दृष्ट्वा कथं चिन्ता इति भवद्भिः एव आलोचनीयं। किन्तु स्वारस्यं तु अस्ति। अतः न हि कदिरजन्यम् अदृष्टं कदरेण क्रियता इत्यत्र प्रमाणमस्ति। यद् विहितं द्रव्यं तेन अदृष्टं प्राप्यते इति वदामः चेत् तस्मिन् स्थाने अन्यदेकं द्रव्यं स्थाप्य प्रतिनिधिरूपेण अदृष्टं जनयतु इति वदामः चेत् तत्र प्रमाणं नास्ति। अत एव न अदृष्टार्थानां प्रतिनिधिः तदुक्तम्।
कुत्र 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 प्रतिनिधिः भवितुं नार्हति इत्यत्र एकं सूत्रं प्रायः तत्र दत्तमस्ति। अत एव कुत्र न देवता अग्नि शब्द क्रियाम् अन्यार्थत्वात् इति। देवता इंद्रादिदेवता स्थाने प्रतिनिधि भवितुम् अर्हति वा? इंद्रमुद्दिश्य अनुष्ठानं कर्तव्यं चेत् इंद्र एव देवता। इंद्रादन्यं तत्र वायुः आगच्छति चेदपि कर्तुं न शक्यते। यतोहि देवता भिन्नत्वं भवति। अतः देवता देवता तावत् इंद्रादिदेवता विषये। अग्नि विषये आहवनीयादि अग्नि तत्रापि प्रतिनिधित्वेन बहु आहवनीयाग्निः नास्ति, अन्य अग्निः अस्ति, औपासनाग्निः अस्ति इति चेत् तदपि अङ्गीकारयोग्यं नास्ति। एवमेव शब्दः मन्त्रः मन्त्रं विना मंत्रं विना कर्मानुष्ठानम् अथवा स्वकीयं मन्त्रम् उक्त्वा कर्मानुष्ठानं कर्तुं शक्यते वा इति चेत् तदपि न भवति। प्रतिनिधिरूपेण मया गणपति पूजां करोमि इति वदामः चेत् कोऽपि अङ्गीकरोति वा? अतः एतेषां तावत् प्रतिनिधिरूपेण स्वीकर्तुं प्रतिनिधिः नास्ति। अनन्तरं क्रिया प्रयाज प्रोक्षणादि एतेषां तावत् प्रतिनिधिः नास्ति। एवं रूपेण निरूपणं कृतमस्ति। अन्यार्थत्वात् अदृष्टार्थत्वात् अतः प्रतिनिधित्वेन च उपादानं कदरादेः उक्तं ग्रन्थेषु तावत् खादिरं नास्ति चेत् कदिरं, सोमः नास्ति चेत् पोतिका, एवं रूपेण तत्र ग्रन्थेषु विधानमस्ति खलु। अतः तस्मात् न यूपस्य केवल अदृष्टरूपत्वं, यूपस्य केवल अदृष्टरूपत्वमेव नास्ति। तत्र दृष्टमपि अस्ति, दृष्ट उपकारकत्वं, दृष्ट संस्कारः अपि भवति। कथम् इत्युक्ते दृष्टानां चेतन तक्षणादीनां चेतनं अतः ओके। अतः केवलं दृष्टार्थत्वम् अदृष्टार्थत्वं नास्ति, किन्तु अपितु दृष्टादृष्ट संस्कारगणो यूपः इति सांप्रदायिकाः। सांप्रदायिकाः इत्युक्ते पार्थसारथिमिश्र प्रभृतयः। एवं प्रकारेण अर्थात यूपस्य अदृष्टार्थत्वम् इति केवलम् अदृष्टार्थत्वं नास्ति, दृष्टादृष्ट संस्कारगणः यूपः यूपे भवति, दृष्टादृष्ट संस्काराः इति। एवञ्च उदुम्बरत्वस्य न यूपमात्रेण नैराकाङ्क्ष्यं दृष्ट संस्कारस्य प्रकारान्तरेणापि संभवात्। इदानीम् औदुम्बरत्वस्य न यूपमात्रेण नैराकाङ्क्ष्यम्, अतः उच्यते यूपः अस्ति खलु।
अपेक्षितः यूपः लब्धः। केवल औदुम्बरत्वस्य यूपमात्रेण आकांक्षा शान्तिः न भवति। दृष्टसंस्कारस्य प्रकारान्तरेण अपि सम्भवात्। दृष्टसंस्काराणि कानि इत्युक्ते दृष्टानां छेदन अस्ति औदुम्बरत्वस्य आकांक्षा। किं भावयेत् इत्याकांक्षा अस्ति इति अस्माभिः उपक्रमे उक्तः। अतः एते वदन्ति अत्र औदुम्बरयूपेण औदुम्बरं यदस्ति तस्य तावत् आकांक्षा शान्ता नास्ति। केवल दृष्ट संस्कारेणैव शान्ता नास्ति। दृष्टसंस्कारस्य प्रकारान्तरेणापि प्राप्तुं शक्यत्वात् दृष्ट अदृष्टसंस्कारद्वयमस्ति यूपस्य इति कृत्वा यद्यपि दृष्टसंस्कारस्य प्रकारान्तरेण प्राप्तुं शक्यते स्म तथापि संस्कारद्वयमपि अत्र निर्दिष्टमस्ति इति कृत्वा औदुम्बरो यूपो भवति इत्यत्र यूपानुवादेन औदुम्बरत्वं यद्विधीयते विधानं यद्भवति तस्य तावत् आकांक्षा अस्ति। किं भावयेत् इत्याकांक्षा अस्ति। आकांक्षा शान्ता नास्ति इति एतैः आरम्भः अर्थात् एवं रूपेण निरूपणं कृतमस्ति। विकृतेरप्यस्ति कथं भावाकांक्षा। एवमेव विकृतावपि कथं भावाकांक्षा अस्ति। सा च तदा शाम्यति यदा उपकार तत्पृष्ठभावेन च पदार्थाः अन्वीयन्ते न तु उपकारमात्र अन्वयेन शाम्यति। तत्र अयं विशेषः। केवल उपकारमात्रेण शान्तिः न भवति। अत्र औदुम्बरो यूपो भवति इत्यत्र विकृतौ अपि प्रकरणं भवति इति निरूपणीयं चेत् केवल उपकारमात्रेण शान्तिः आकांक्षा शान्ता न भवति विकृतेः। उपकारपृष्ठभावेन पदार्थस्यापि अपेक्षा अस्ति। पदार्थः कः इत्युक्ते औदुम्बरयूपः। उपकारं तावत् येन केनापि प्राप्तुं शक्यते स्म यूपान्तरेण, किन्तु औदुम्बरयूपेन इति साक्षात् विधानमस्ति इति कृत्वा औदुम्बरत्वं विधीयते इति कृत्वा अत्र उपकारपृष्ठभावेन पदार्थयस्यापि अन्वयः भवति इति कृत्वा तावत्पर्यन्तं तस्य तावत् उपशमनं न भवति। आकांक्षा उपशमनं न भवति। अतश्च इन्द्रियभावनायाः करणाकांक्षा दद्नः करणत्वेन अन्वये जाते इदानीं दद्नेन्द्रियकामस्य जुहुयात् इति अस्ति। गुणफलसम्बन्धविधिः इति उच्यते। दद्ना इन्द्रियरूपं फलं भावयेत्। कथनेन भवति वा? दद्ना इन्द्रियरूपं फलं भावयेत्। तत्रापि कथं? होमः अपेक्षितः। तत्र आश्रयम् अपेक्षते। होमाश्रितदद्ना इन्द्रियरूपं बलं भावयेत् इति तत्र वाक्यार्थम्। सत्यं। होमस्य तावत् आश्रयत्वं तत्र गौणरूपेण अस्ति। वाक्ये तथा न दृश्यते। तद्वत् अत्रापि अतश्च यथा इन्द्रियभावनायाः करणाकांक्षा दद्नः करणत्वेन अन्वये जाते सिद्धस्य करणत्व अनुपपत्या होमस्य आश्रयत्वेन अन्वयं यावदनुवर्तते यावत्पर्यन्तं होमस्य तावत् आश्रयत्वं न सिद्ध्यति दद्नः तावत्पर्यन्तं दद्ना
यज्ञेन्द्रियकामस्य जुहुयात् इत्यस्य वाक्यस्य तात्पर्यार्थः न मिलति। होमाश्रित दद्ना इंद्रिय रूपम फलम भावयेत् इति गुण फल संबंधम अनेन बोधितम् अस्ति। अतः होमः तत्र होमस्य तावत् आश्रयत्वम् अस्ति। तावत्पर्यन्तं निवृत्तिः न भवति। आकांक्षा यानी आकांक्षा उपशमनं कदा भवति इत्युक्ते यावत्पर्यन्तं होमाश्रयः दद्मः न सिद्ध्यति तावत्पर्यन्तमपि तस्य तावत् निवृत्तिः न भवति। न तु दधि अन्वयमात्रेण निवर्तते। आश्रयत्वेन च गृह्यमाणो होमः करणाकांक्षैव गृह्यता इत्युच्यते। आश्रयत्वेन च गृह्यमाणो होमः करणाकांक्षैव गृह्यता इत्युच्यते। अतः होमस्य तावत् तत्र आश्रयत्वं भवति। यावत्पर्यन्तं होमस्य आश्रयः न भवति दद्मः तावत्पर्यन्तं तस्य निवर्तनम् आकांक्षा उपशमनं न भवति। दद्मा इन्द्रियरूपं फलं भावयेत्। कथम् इति चेत् होमाश्रयं प्राप्य तावत्पर्यन्तं तस्य आकांक्षा न शाम्यते। एवं विकृतेः कथं भावाकांक्षा न उपकार अन्वयमात्रेण निवर्तते उपकार पृष्ठभावेन यावत् पदार्थान्वयम् अनुवर्तते। तदेव उक्तं विकृतौ आकांक्षा कथं भावाकांक्षा तावत्पर्यन्तं तिष्ठति यावत्पर्यन्तं पदार्थानामपि अन्वयः न भवति। केवल उपकार मात्रस्य अन्वयेन न सिद्ध्यति उपकार पृष्ठभावेन पदार्थस्यापि अन्वयः यावत्पर्यन्तं न सिद्ध्यति तावत्पर्यन्तमपि तस्य आकांक्षा तथैव तिष्ठति। अतश्च उपकार पृष्ठभावेन गृह्यमाणाः पदार्थाः कथं भावाकांक्षैव गृह्यन्ते। उपकार पृष्ठभावेन गृह्यमाणाः पदार्थाः कथं भावाकांक्षा रूपेण अतः अत्र कथं भावाकांक्षा अस्ति इत्यर्थः। उपकार पृष्ठभावेन पदार्थानां विधानात् अत्र कथं भावाकांक्षा इति नाम्ना तत्र गृहीतुं शक्यते इत्यर्थः। तत्र प्राकृताः पदार्थाः कथं भावाकांक्षया गृह्यमाणा अपि न प्रकरणग्राह्याः। इदानीं प्राकृताः प्रकृतितः विकृतौ आगताः खलु। अंगानां तत्र प्रतिदेशात् प्राप्तिः भवति खलु। तेषां प्रकरणात् ग्रहणं भवति वा पुनः प्रश्नः न भवति इति पूर्वमेव उक्तं। पुनः अत्र वदन्ति किं वदन्ति प्राकृताः पदार्थाः कथं भावाकांक्षया गृह्यमाणा अपि न प्रकरणग्राह्याः। किन्तु केन प्रमाणेन ग्राह्याः इत्युक्ते प्रकृत्युपकारकतया तेषाम् आकांक्षा अभावात्। प्रकृत्युपकारकतया तेषाम् आकांक्षा शान्ता अस्ति इति कृत्वा तेषाम् आकांक्षा नास्ति इति कृत्वा कथं भावाकांक्षा विकृतौ शान्ता इत्यतः पुनः तत्र आकांक्षा नास्ति इति कृत्वा तत्र एका आकांक्षा एव अस्ति इति कृत्वा अंगानां कदाचित् तत्र प्रकरणरूपं प्रमाणं न भवति इति पूर्वम् उक्तमस्ति। तद्वत् अत्र विकृतौ क्लुप्तोपकारकाः सन्ति। क्लुप्तोपकारकाणि अंगानि अतः तेषाम् आकांक्षा अभावात्। औदुम्बरत्वादयस्तु अन्य उपकारकतया साकांक्षाः। इदानीम् औदुम्बरयुपो भवति इत्यत्र पुनः आगतम्। अत्र तु अन्यान् उपकारकतया अन्य अनुपकारकतया तत्र उपकारः न कृतः। अन्य विभागः सम्यक् स्पष्टरूपेण क्रियते चेत् भवति। अन्य अनुपकारकतया
साकाङ्क्षाः आकाङ्क्षासहिताः सन्ति इति कृत्वा पशु नियोजन यूपपृष्ठभावेन यावत् कदिरत्वम् आयाति तावत् विधीयन्ते इति युक्तां तेषां प्रकरणात् ग्रहणम्। अत्र कदिरत्वं यावत् आयाति तत्पूर्वमेव औदुम्बरो यूपो भवति इत्यनेन तावत् यूपस्य तावत् औदुम्बरत्वम् अपि विधीयते विकृतौ। अतः प्रकरणात् ग्रहणम् उचितम्। यदि कदिरम् आगतम् अस्ति प्रकृतितः चेत् पुनः चिन्ता नासीत्, किन्तु नागतम्। आगच्छति वा इति धिया कदाचित् आगत्य उपविशति इति धिया किं कृतं, स्वस्थाने एव एतत् औदुम्बरत्वं गतम्। सत्यं प्रागेव। अतः नियोजन पृष्ठभावेन यावत् खादिरत्वम् आयाति तावत् विधीयन्ते इति युक्तं तेषां प्रकरणात् ग्रहणम् उभयाकांक्षा सत्वात्। अतः औदुम्बरो यूपो भवति इत्यत्र औदुम्बरत्वं यूपस्य यत् विधानम् अस्ति तत्तावत् प्रकरणादेव गृह्यते इति विचारः। यदि हि यूपपृष्ठभावेन खादिरत्वं विहितं स्यात्, मया इदानीम् उक्तं विहितमस्ति चेत् ततो विकृतेः आकांक्षा अभावात् औदुम्बरत्वं न प्रकरणग्राह्यं स्यात्। मया इदानीमेव उक्तमस्ति, यदि औदुम्बरत्वम् अस्ति प्रकृतितः एव आगच्छति, प्रकृतितः पुनः अत्र विधानं किमर्थं व्यर्थं। न विहितम् अस्ति इत्यतः अत्र तावत् विकृतौ अस्य ग्रहणं कृतमस्ति, तस्य आकांक्षा अपि अस्ति। विकृतौ अपि कथं भावाकांक्षा अस्ति, अस्यापि किं भावेत् इत्याकांक्षा अस्ति। अतः उभयाकांक्षा रूपं प्रमाणं विशिष्टं स्थलम्। एतत् सर्वसामान्येन विकृतौ प्रकरणं न भवति इति तु जनरल रूल। कदाचित् एक्स्क्यूज इत्युक्ते अत्र एवं प्रकारेण तत्र तत्र भवति। अतः सर्वसामान्येन सर्वे नियमाः अपि कदाचित् भिन्नाः भवेयुः। संदर्भं स्थानं दृष्ट्वा एवं रूपेण व्यत्यासः अपि भवति। न च एतदस्ति चोदकस्य कदिरत्व अविषयत्वात्। चोदके तावत् कदिरत्वं तावत् कदिरत्वविषयः एव नागतः नास्ति अविषयत्वात्। प्रकृतौ कदिरत्वं खादिरत्वं नैव विहितमस्ति, अतः एव एवं समस्या जाता। इदानीं पुनः ननु यदि यावत् खादिरत्वम् आयाति तावदेव औदुम्बरत्वं विधीयते, तदा तेन खादिरत्वबाधो अप्राप्तबाधः स्यात्। अप्राप्तबाधः बाधः द्विविधः, प्रायः मया तावत्पर्यन्तं गम्यते। इदानीं यदि यावत् खादिरत्वम् आयाति तावदैव औदुम्बरत्वं विधीयते, तदा तेन खादिरत्वबाधो अप्राप्तबाधः स्यात्। सत्यं खलु? तस्य आगमनात् पूर्वमेव अन्यः तत्र स्थितः अस्ति चेत् प्राप्त्यनन्तरं स्थितः प्राप्तिपूर्वमेव स्थितः वा? प्राप्तिपूर्वमेव। यावत् खादिरत्वम् आयाति तावदैव औदुम्बरत्वस्य विधानं भवति इति कृत्वा औदुम्बरत्वं विधीयते इति स्वीकारे अत्र
अप्राप्त बाधः। प्राप्तस्य बाधः विचारः अन्यः। अत्र अप्राप्तः कदाचित् सः आगत्य उपविशति इति धिया किं क्रियते? विद्यमानः एव अग्रे उपविशति। सत्यं तथा खादिरत्वं यावत्पर्यन्तं नैव प्रविष्टः, आगमनात् पूर्वम् अत्र किं क्रियते? आगच्छेयुः, आगच्छति कदाचित् इति धिया औदुम्बरस्य तावत् विधानमस्ति इति कृत्वा अत्र अप्राप्तबाधः स्यात्। तार्तीयबाधवत्। तार्तीयबाधवत् इत्युक्ते प्रायः तृतीयाध्याये बाधः अस्ति, स एव तार्तीयबाधः। तृतीयाध्याये बाधः भवति। कुत्र इति जानाति खलु? इत्युक्ते श्रुत्या विनियोगः भवति, लिङ्गेनापि विनियोगः भवति। ऐन्द्रियागारपत्यम् उपतिष्ठते इत्यत्र यदि श्रुत्या ऐन्द्रियागारपत्यम् उपतिष्ठते इत्यत्र श्रुत्या किम् उच्यते? कस्य अङ्गत्वं? गार्हपत्योपस्थानाङ्गत्वम् अस्य मन्त्रस्य। लिङ्गेन इन्द्रोपस्थानाङ्गत्वम् इति जिज्ञासा अस्ति। द्वयोर्मध्ये किं कर्तव्यमिति। सत्यम् ऐन्द्रियागारपत्यम् एवमेव सर्वत्र तृतीयाध्याये। तत्र श्रुतिनिरूपणावसरे अस्माभिः किं कृतमस्ति? श्रुतिः लिङ्गापेक्षया प्रबला, अतः श्रुत्या अस्य मन्त्रस्य गार्हपत्योपस्थानाङ्गत्वं न तु लिङ्गात् इन्द्रोपस्थानाङ्गत्वम्। इन्द्र लिङ्गस्य विचारः एव न कृतः, न आरब्धः। श्रुतिनिरूपणावसरे अस्माभिः लिङ्गः दुर्बलः, तर्हि प्रबलप्रमाणेन दुर्बलस्य बाधः। प्रबलप्रमाणं, प्रबलं प्रमाणं किं? श्रुतिरूपं प्रमाणम्। एवमेव लिङ्गवाक्योर्मध्ये वाक्येन एवं कदाचित् स्यात् इति धिया लिङ्गं पूर्वमेव प्रवर्तते, पूर्वमेव विनियोगं कल्पयति। अतः प्राप्तिपूर्वमेव निर्णयः, प्रिकाशन्स् इति उच्यते खलु। पूर्वमेव आलोचनं कृत्वा एवं रूपेण बाधः अङ्गीकृतः अस्ति। अतः अप्राप्तबाधः। तार्तीयबाधो द्विविधः। तथा हि बाधो द्विविधः, अप्राप्तबाधः प्राप्तबाधश्चेति। इदानीम् उक्तं तत्र तार्तीयो बाधो अप्राप्तबाधः। तार्तीय इत्युक्ते तृतीयाध्याये श्रुतिलिङ्गवाक्यप्रकरणस्थानसमाख्यानां समवाये पारदौर्बल्यम् अर्थविप्रकर्षात् इत्यनेन निरूपितम्। श्रुतिः लिङ्गापेक्षया प्रबला, लिङ्गं वाक्यमपेक्षया प्रबलम्, एवं रूपेण परस्पर सर्वेषां समवाये कस्य ग्रहणम् इत्युक्ते श्रुतेः ग्रहणम्। हैर्यारिक्ये इति उच्यते खलु। प्रबलः श्रुतिः, अनन्तरं लिङ्गम्, अनन्तरम् एवं रूपेण। तथा तावत् अप्राप्तबाधः। अन्येन प्रमाणेन कदाचित् प्रवेशः विनियोगः कल्पयितुं शक्यते कदाचित् इति आलोच्य तत्पूर्वमेव यदि विनियोगम् उच्यते तत्र प्राप्तिपूर्वमेव तत्र विनियोगः कृतः इति कृत्वा तत्र अप्राप्तबाधः। तत्र हि यावत् दुर्बलेन प्रमाणेन विनियोगः कर्तुम् आरभ्यते तावदेव प्रबलप्रमाणेन विनियोगः क्रियते इति तद्बाधो तद्बोधितेन इतरबाधो अप्राप्तबाधः। इदानीम् उक्तं दुर्बलं प्रमाणं प्रबलं प्रमाणम्। अनेन प्रमाणेन एवं रूपेण कदाचित् कल्पनं भवितुम् अर्हति इति कृत्वा तथा चिन्तनं कृत्वा तत्पूर्वमेव
अत्र विनियोगः कल्प्यते चेत् तत्र अप्राप्तबाधः दुर्बलप्रमाणस्य अप्रवृत्तत्वात्। दुर्बलप्रमाणस्य विचारः एव न कृतः, लिङ्गं नाम किम् इति अनन्तरम् आगच्छति, किन्तु तत्पूर्वमेव श्रुतिलिङ्गयोः श्रुते प्राबल्यम् इति विचारः अस्माभिः कृतः अस्ति। प्राकृतस्य तु अङ्गस्य विकृतौ चोदकप्राप्तस्य प्रत्याम्नानात् अर्थलोपात् प्रतिषेधाद्वा यो बाधः सः प्राप्तबाधः। प्राकृतानाम् अंगानाम् अर्थात प्रकृतौ पठितानां विकृतौ अनुष्ठानम् अस्माभिः क्रियते। प्रकृतिवत् विकृतिः कर्तव्या इति धिया। इदानीम् आग्नेयवत् सौर्यस्य अनुष्ठानं कर्तव्यम्। अस्तु, तर्हि अंगानाम् उपदेशात् तत्र प्राप्तिः अस्ति, विकृतौ तावत् अतिदेशात् प्राप्तिः भवति। यानि अंगानि प्रकृतौ पठितानि सन्ति तानि सर्वाण्यपि विकृतौ आगच्छन्ति। आगच्छन्ति इत्युक्ते आगतेषु इदानीं बाधः, अर्थात् प्राप्तबाधः। अत्र प्राप्तबाधः अस्ति खलु। विकृतौ तावत् अंगानां प्राप्तिः सहजरूपेण भवति, प्राप्तस्य तावत् मास्तु इदानीम् इति अस्माभिः उच्यते चेत् प्राप्तबाधः भवति। अतिदेशशास्त्रानुसारं विकृतौ अंगानाम् अतिदेशात् प्राप्ति संभवे तत्र प्राप्तानाम् अंगानां कदाचित् उपयोग रहितत्वाद्वा अथवा प्रतिषेधाद्वा अथवा प्रत्याम्नानाद्वा बाधः अंगीक्रियते, सः बाधः प्राप्तबाधः इति। एतत् सर्वं मीमांसाशास्त्रे दशमाध्याये बाधा निरूपणावसरे दशमाध्याये आगच्छति। बाधविचारः, तृतीयाध्याये अप्राप्तबाधविचारः, दशमाध्याये प्राप्तबाधविचारः। प्राकृतस्य तु अंगस्य विकृतौ चोदकप्राप्तस्य प्रत्याम्नान अर्थलोपात् प्रतिषेधाद्वा यो बाधः स प्राप्तबाधः। इदानीमेव उक्तं प्रत्याम्नानात् बाधः, प्रतिषेधात् बाधः, अनन्तरम् अर्थलोपात् बाधः। एवं प्रकारेण बाधत्रैविध्यं दशमाध्याये विचारितः अस्ति। इदानीं प्रत्याम्नानात् इत्यस्य अर्थः विरुद्धपदार्थ आम्नानात्। विरुद्धपदार्थं विकृतौ, प्रकृतौ किम् अस्ति? प्रकृतौ दशपूर्णमासयोः कौशं बर्हिः इत्यनेन विहितं कुशदर्भ, कुशस्य विधानम् अस्ति प्रकृतौ दशपूर्णमासेष्टि मध्ये। अनन्तरं रौद्रीं रोहिणीम् आलभेत अभिचरन् इति वाक्यविहित अभिचारे इष्टिः एका इष्टिः अस्ति। तो इष्टित्वात् दशपूर्णमासस्य विकृतिः। प्रकृतौ कुशमयं बर्हिः, कुशः बर्हिरूपेण उपयुज्यते। विकृतौ किम् अस्ति इत्युक्ते शरमयं बर्हिः इत्यनेन बर्हिकार्ये शराणां विधानम् अस्ति। अर्थात विरुद्ध पदार्थ आमनानात् यत्र बाधः भवति तत्र प्रत्याम्नानात् बाधः। कुशः कुत्र अस्ति, शरः कुत्र अस्ति?
कुशविरुद्धं विकृतौ तावत् आभिचारकर्म यत्र अस्ति इष्टि तत्र तावत् शरमयं बर्हिः इत्यनेन तावत् कुशमयं बर्हिः यस्य प्रकृतात् यदागतमस्ति तस्य तावत् बाधः क्रियते चेत् प्रत्याम्नानात् बाधः, प्रति आम्नानात्, विरुद्ध आम्नानात् एकः बाधः। अनन्तरं तदेव यथा प्राकृतानां कुशानां प्रतिकूल शरनामना शर आम्नानात् मूले एतत् प्रत्याम्नानात् बाधस्य उदाहरणं। कुशमयं बर्हिः इत्यत्र दर्शपूर्णमासेष्ठौ विहितस्य विकृतौ तावत् शरमयं बर्हिः इति उच्यते चेत् इति स्वीक्रियते चेत् तत्र प्रत्याम्नानात् बाधः इति। द्वितीयं किमस्ति? अर्थलोपात् बाधः। कुत्र? सामान्यरूपेण दर्शपूर्णमासेष्ठि मध्ये व्रीहीणां विदुषीभावं जनयितुम् अवहननं क्रियते। अवहननं नियमविधिः अस्ति। अवहननेनैव तण्डुलनिष्पत्तिः कार्या। साधनान्तराणां बहूनां सत्त्वेपि केवल अवहननेनैव इति नियमपूर्वसिद्धिर्भवति इति। इदानीं विकृतौ एका इष्टिः अस्ति, कृष्णलेष्टिः। प्राजापत्यं घृते चरुं निर्वपेत् कृष्णलमायुष्कामः इति विहिता आयुष्कामेष्टि अंगभूत आयुष्कामेष्टि शतकृष्णलम् आयुष्कामः। अत्र कृष्णलानां स्वर्णकण्डरूपतया कृष्णल इष्टिः इत्यत्र कृष्णलम् इति शब्दस्य अर्थः कः इत्युक्ते स्वर्ण, स्वर्णतण्डुलं, स्वर्णकण्डः। अत्र स्वर्णकण्डस्य अवहननम् अपेक्षितं वा? तेन किमपि प्रयोजनम् अस्ति वा? प्रकृतौ तु व्रीहीणां तावत् अवहननम् अपेक्षितमासीत्, यतोहि तत्र प्रयोजनम् अपेक्षते, प्रयोजनमासीत्, विदुषीभावम् अपेक्षते, तण्डुलनिष्पत्तिः कार्या, तण्डुलनिष्पादनं कर्तव्यमासीत्, तेन पुरोडाशनिर्माणं भवति स्म। तत्र तु अनिवार्यम् अपेक्षितं, नियमापूर्वसिद्धिः भवति। इदानीं विकृतौ कृष्णलेष्टिमध्ये कृष्णलचरुः अस्ति, सुवर्णतण्डुलं। सुवर्णतण्डुलस्य अथवा सुवर्णखण्डस्य तावत् अवहननं तावत् न अपेक्षते, यतोहि प्रयोजन अभावात्। अर्थलोपात् इत्यस्य अर्थः, अर्थो नाम प्रयोजनं, प्रयोजन अभावात् तत्र बाधः। सुवर्णतण्डुलस्य सुवर्णखण्डस्य तावत् अवहननेन न किमपि प्रयोजनम् अस्ति। प्रयोजनं यत्र नास्ति तत्र अवहननं किमर्थम्? अतः अर्थलोपात् बाधः इति बाधस्य द्वितीयः प्रकारः, अर्थलोपात् बाधः इति। अनन्तरं तृतीयमस्ति, तस्यैव मूलं किमस्ति? यथा वा अवघातस्य कृष्णलेषु वैतुष्यरूपप्रयोजन लोपात् बाधः, वैतुष्यरूपप्रयोजन अभावात् बाधः। अनन्तरं तृतीयं किमस्ति? होतृवर्णं, प्रतिषेधात् बाधः। तृतीयः बाधः। प्रतिषेधः कुत्र इत्युक्ते पित्रेष्टौ, पित्रेष्टि, तत्रापि पुनः इष्टिः, पित्रेष्टिः। तत्र महापितृयज्ञः, महापितृयज्ञे होतृवर्णस्य, होतृवर्णं न भवति। अस्याश्च दर्शपूर्णमासविकृतित्वेन ततो अतिदेशतः प्राप्तस्य होतृवर्णस्य इत्यर्थः। अत्रापि
न होतारं वृणीते इत्यनेन होतृवर्णं महापितृयज्ञे न अपेक्षते। पित्रेष्टि विकृतौ अस्ति। प्रकृतौ तु आचार्यादि वर्णं तावत् तत्र आसीत्। तद्वत् अत्रापि वर्णम् अस्ति वा इति चेत् होता तस्य तावत् वर्णादिकं। वर्णम् इत्युक्ते किं भवति? वर्णाभरणं यज्ञस्य पूर्वं तावत् ऋत्विक् जनानां कृते दीयते खलु। मधुपर्करूपेणापि इदानीं वस्त्रादिकमपि यच्छन्ति। आनत्यर्थं स्वीक्रियते, किन्तु तत्पूर्वं तावत् तस्य सन्तोषार्थं वस्त्रादिकं प्रथममेव दत्वा अस्मिन् कर्मणि वृणीतोऽस्मि सत्यं वा? अस्तु यथा शास्त्रं कर्म करिष्यामः इति ऋत्विक् जनाः वदन्ति। सत्यं वा? अस्य कर्मस्य निष्पत्तौ भवन्तो अभ्यर्थितं मया सुप्रसन्नैः प्रकर्तव्यं कर्मेदं विधिपूर्वकम् इति मन्त्रादिकम् उक्त्वा तस्मिन् समये तावत् एकैकस्य वर्णादिकं क्रियते। तादृशं वर्णं तत्र होतृवर्णं तत्र पितृष्टिमध्ये नास्ति इति कृत्वा अत्र प्रतिषेधात् बाधः। एवं प्रकारेण बाधस्य विचारः प्राप्तबाधः अनन्तरम् अप्राप्तबाधः द्वयोर्मध्ये कः व्यत्यासः? एकः तृतीयाध्यायस्य विषयः, अन्यः दशमाध्यायस्य विषयः। एवं रूपेण अत्र स्थापितम्। औदुम्बरत्वेन च कदिरत्वबाधः प्राप्तबाध एव वक्तव्यः शरकुशन्यायेन। इदानीम् एते शरकुश इत्युक्ते प्रकृतौ कुशस्य विधानमासीत्, विकृतौ तावत् शरस्य विधानमस्ति। अतः अत्रापि प्राप्तबाधः एव वक्तव्यः। चोदकस्य च कदिरत्व अविषयत्वे प्राप्त्यभावात् तदनुपपत्तिः स्यात् इति। चोदकस्य च खादिरत्व अविषयत्वे प्राप्त्यभावात् तद अनुपपत्तिः स्यात्। तत्र तु कदिरत्वं विहितमस्ति चेत् तस्य आगमनं भवति इति कृत्वा तत्पूर्वमेव औदुम्बरस्य विधानं भवति स्म। तस्य अप्राप्तत्वात् विकृतौ सुतरां नास्त्येव खलु। विकृतौ तावत् खादिरत्वं न भवति इति कृत्वा तत्र बाधः यः अस्ति सः प्राप्तबाधः एव स्यात् इति। एवं बाधद्वयोः विचारः अनेन निरूपितः। एतावता प्रायः आचार्याः अपि समागताः। ममापि दूरवाण्या सूचना अस्ति अस्माकं वर्किङ्ग् डे 4:30 मध्ये एव मीटिङ्ग् अस्ति इति श्रुतं। भवतु यथा कथञ्चित् समये एव विशिष्य अस्माभिः प्राप्तबाध अप्राप्तबाध द्वयोर्विचारः अपि कृतः अस्ति। अतः प्रकरणं क्रियया एव विनियोजकं, विकृतौ प्रकरणं न भवति। विकृतौ प्रकरणं न भवति इत्यत्र पुनः अपवादः, यथा औदुम्बरो यूपो भवति इत्यत्र विकृतौ अपि प्रकरणेन विनियोगः भवति। अनन्तरं तत्र बाधविषये प्राप्तबाधः अनन्तरम् अप्राप्तबाधः। तृतीयाध्याये अप्राप्तबाधविचारः श्रुतिलिङ्गादिषु, अनन्तरं दशमाध्यायस्य प्राप्तबाधविचारः अर्थलोपात् प्रत्याम्नानात् प्रतिषेधात्। एवं प्रकारेण बाधस्य विचारः अपि प्रसङ्गात् अत्र प्रकरणनिरूपणावसरे इदानीं प्रदर्शितः। अतः सर्वेभ्यः पुनः एकवारं धन्यवादम् उक्त्वा विरम्यते। उमेशभट्टवर्येभ्यः धन्यवादान् व्याकुर्मः। ह्यः सायङ्काले आगताः। अत्र तेषां तु अध्ययन अनध्ययनव्यवस्थया विरामः दीयते।
अतः अत्र पञ्चमी भवति इति कृत्वा तेषां विश्वविद्यालये अद्य विरामः नास्ति, तथापि अत्र आगत्य अस्मत्कृते पाठितवन्तः। यद्यपि प्रत्यक्षतया छात्राः नैव सन्ति, आन्लैन् द्वारा बहवः अत्र शृण्वन्ति। एतेभ्यः सम्यक् पाठितवद्भ्यः अस्मत्पक्षतः, विश्वविद्यालयपक्षतः, कार्यशालापक्षतश्च धन्यवादान् व्याहरामः। अधुना अस्याः कक्ष्यायाः अध्यक्षाः भवन्ति आमन्त्रिताः द्वैतवेदान्ते निष्णाताः एवं न्यायशास्त्रे च। मया श्रुतं द्वैतवेदान्तः अधीयते चेत् अवश्यं न्यायशास्त्रमपि अध्येतव्यं, यतः वाद प्रतिवादकरणार्थम् अवश्यं न्यायशास्त्रम् अध्येतव्यम् इति श्रुतम्। अतः तत्रापि एते निष्णाताः महतां हरिदासभट्टादीनां सविधे अधीतवन्तः। अन्यच्च रूल्स् अण्ड् रेगुलेशन्स् नाम सर्वेष्वपि विषयेषु सम्यक् जानन्ति। अदेव प्राच्य प्रतीच्य पश्चिमाः इति एवं रीत्या उच्यते खलु। अत्र एते सर्वेष्वपि विषयेषु इदम् इत्थम् इति वदन्ति तादृशाः आचार्याः। सर्वेपि यतैः उच्यते चेत् श्रद्धदानाः सन्तः सर्वं स्पष्टं शृण्वन्ति। तादृशाः अत्र आगताः, तेषां शरीर अस्वास्थ्यमस्ति, तथापि ह्यः मया परह्यः प्रार्थिताः। शरीर अस्वास्थ्यम् इत्युक्तम्, अनन्तरम् अद्य आगमिष्यामि इत्युक्तवन्तः। मध्याह्ने फ़ोन् कृतवान्, इदानीं सायङ्काले आगमिष्यामि इति अधुना फ़ोन् कृतवन्तः। अधुना आगन्तुं शक्यते वा, अवकाशः अस्ति वा इति। आगच्छन्तु कृपया, भवद्भिः आगम्यते चेत् अलम् इति प्रार्थितवान्। ते आगताः, तान् अनुनन्दे सम्प्रार्थये कृपया छात्रेभ्यः द्वित्राणि वाक्यानि बोधनीयानि इति। श्रीगुरुभ्यो नमः। हरिः ओम्। श्रीमल्लक्ष्मी नृसिंहस्य श्रियं दिशतु मे नखः स्वभक्ताभीष्टदानाय समुपात्तदशाकृतेः। मान्याः डॉक्टर टी उमेश वर्याः मम अत्यन्तं सुपरिचिताः, प्रायः 20 वर्षेभ्यः प्राक् ते अत्र समागताः। ममापि आगमनम् अत्र जातम्। आवयोर्मध्ये घनिष्ठः कश्चन सम्बन्धः विद्यते। यस्मिन् कस्मिंश्चिदपि विषये आवयोर्मध्ये चर्चाः भवन्ति, तथा सहृदयाः सन्ति ते। तेषां सान्निध्ये ममापि आगमनं मोदाय कल्पते, यतः तैः उक्तं प्राप्तबाधः अप्राप्तबाधः इति। इदानीं बाधः तेषां प्राप्तः। एवम् अयं कश्चन कार्यक्रमः मीमांसाशास्त्रे कार्यशाला इति। 15 दिनानि खलु। 15 दिनानि तावत् इयं कार्यशाला आयोजिता विद्यते छात्राणाम् उपयोगाय। कार्यशालायाः आयोजने एतस्य पृष्ठतः बहूनि कार्याणि जातानि। आचार्याः पुनः पुनः कार्यालयं गत्वा अधिकारिणः ये सन्ति तान् प्रार्थयित्वा ते बहु परिश्रमं कृतवन्तः। एवमेव एतेषां सहायकाः भवन्ति महेशभट्टवर्याः, तेपि बहूनि कार्याणि कृतवन्तः। प्रायः अहं जानामि मासत्रयादारभ्य सः परिश्रमं कुर्वन् अस्ति एतस्मिन् विषये। तथा महान् प्रयासः कार्यक्रमस्य आयोजने सञ्जातः, यतोहि मीमांसाशास्त्रस्य ज्ञानं सर्वेषां भवतु। केचन मीमांसां पठितुम् आगच्छन्ति, बहवः नागच्छन्ति, अन्यशास्त्रेषु सन्ति। अन्यशास्त्राणि ये पठन्ति तेषामपि मीमांसाज्ञानं किञ्चित् भवेत्। यतोहि मीमांसाशास्त्रं यथा वैदिकं शास्त्रं भवति तथा लौकिकमपि शास्त्रं भवति। यतोहि इदानीम् आचार्यैः उक्तं, प्रायः भवन्तः अपि जानन्ति, श्रुतिलिङ्गवाक्यप्रकरणस्थानसमाख्या इत्यादि रीत्या तात्पर्य निर्णायक कारणानि सन्ति।
तत्र श्रुतिं त्यजन्तु। लिंग वाक्य प्रकरण स्थान समाख्यादीनि यानि सन्ति तानि प्रायः अस्माकं व्यवहारेषु अपि विद्यन्ते। यदि वयं तान् परित्यज्य भाषणं कुर्मः वयं सर्वथा अप्रस्तुताः भवेम। तत् परित्यज्य यदि वयं यत्किमपि भाषणं वा भवतु व्यवहारं वा भवतु यत्किमपि तत् न्यायालयीय व्यवहारो वा भवतु कार्यालयीय व्यवहारो वा भवतु वैद्यकीय व्यवहारो वा भवतु यत्किमपि वा भवतु सांसारिक व्यवहारो वा भवतु तत्र सर्वत्रापि एते नियमाः अनुसर्तव्याः। यद्यपि लोके सामान्यतः यत् इंटिग्रिटी अथवा सामान्य नियमाः इति ये वयं यान् कथयामः ते सर्वेपि शास्त्रे निहिताः। शास्त्रे तदेव प्रतिपाद्यते। अतः तानि लिंगानि कथं शास्त्रे प्रयुक्तानि प्रकरणम् इदानीं प्रकरणबाह्यं किञ्चित् वदामश्चेत् किं प्रयोजनं? स्थानबाह्यं किञ्चित् भवति चेत् किं प्रयोजनं? प्रयोजनमेव नास्ति। यदि प्रकरणम् अस्ति स्थानम् अस्ति समाख्या अन्यत्र कुत्रापि अस्ति चेतेव तस्य प्राबल्यं भवति तत्र निर्णयः सम्पद्यते नो चेत् किमपि न सम्भवति। एवं न केवलं मीमांसाशास्त्रं न्यायशास्त्रेपि तथा सन्ति। तथा तत्त्वानि बहूनि निहितानि। वेदान्तशास्त्रं तु जीवनशास्त्रमेव। वेदान्तशास्त्रं भवति जीवनशास्त्रम्। अन्ततः सर्वोपि वार्धक्ये अन्ततः नाम वार्धक्ये सर्वोपि जनः इच्छति अलं भोः अलं। केचन नेच्छन्ति ते तु विलक्षणाः परन्तु अलम् इति यदा कदाचित् मनसि भात्येव। अतः तादृशानाम् आधारभूतं शास्त्रं भवति वेदान्तशास्त्रं। तत्रापि भगवद्गीता। एवं शास्त्राणां प्रासंगिकता का अस्ति आधुनिक संदर्भे इति बहवः पृच्छन्ति। मूर्खाः ते। स्पष्टमहं वदामि शास्त्राणां प्रासंगिकता अस्ति वा न वा इति ते प्रश्नं पृच्छन्ति खलु ते सर्वथा मूर्खाः इति अहं शतशः वदामि। अतः शास्त्राणां प्रासंगिकता अस्ति जीवनेपि उपयोगिता अस्ति। तदर्थम् अहं सर्वानपि छात्रान् प्रार्थयामि सर्वेषु शास्त्रेषु भवतामेव अयम् अवकाशः। अन्येषां नास्ति इति दुःखमस्ति मम मनसि। भवन्तः भाग्यवन्तः पुण्यशीलाः। अतः अत्र समागताः। कृपया भवन्तः सर्वेपि सर्वेषु शास्त्रेषु किञ्चित् किञ्चित् वा तत्र मूलं किमस्ति कानि तत्त्वानि सन्ति इति परिचयं प्राप्नुवन्तु। तेन अस्माकं जीवनस्य उन्नतिः भवति व्यक्तित्व विकसनं भवति। पर्सनालिटी डेवलपमेंट इति कथयामः खलु। व्यक्तित्व विकसनं तेन भवति। अस्माकं चिन्तने परिवर्तनम् आगच्छति। वयं कूपमण्डूकाः सर्वथा न भवेम इति उक्त्वा पुनः एकवारम् आचार्याणां कृते मम हार्दान् धन्यवादान् वितनोमि। श्रुतवतां भवतां सर्वेषां कृतेपि धन्यवादान् उक्त्वा विरमामि। नमो नमः। अद्भुतरूपेण उद्बोधितः आचार्यैः। अत्र कुलपतिवर्यैः तद्दिने एव उक्तं सर्वेषु शास्त्रेषु सर्वेषामपि छात्राणां परिचयः यथा भवति तथा कार्यशाला अत्र आयोजनीया। तदर्थमेव तत्रापि विशिष्य मीमांसाशास्त्रं यतः साहित्ये अधुना यतैः उक्तं सादृश्यम् आधारीकृत्यैव अतिदेशः प्राप्यते इति। तत्र साहित्ये उपमालङ्कारः एवं रूपकालङ्कारः सर्वेपि अलङ्काराः एवमेव वेदादेव सर्वेपि अलङ्काराः प्रभवन्ति। अतः मीमांसाशास्त्रेण विना किमपि न सिद्ध्यति। वेदान्तेपि सूत्रकारः स्वयं भगवान् बादरायणः वदति तत्र तत्र तदुक्तम् इति प्रधानवदेव तदुक्तं हाणवदोपायनशब्दशेषत्वात् कुशाच्छन्दस्तुत्युपगाणवत् तदुक्तम् इति। यत्र यत्र तदुक्तमिति उच्यते प्रायः मीमांसा सूत्राण्येव तत्र आचार्यैः परामृष्टानि। तस्मात् अत्र मीमांसाशास्त्रस्य
सर्वशास्त्रोपकारकत्वं सर्वलौकिकोपकारकत्वं च अस्ति। तदर्थम् आचार्याणां यद् तैः बोधितं तद् अतः तेभ्यः धन्यवादान् व्याकुर्मः। अधुना यत्किञ्चित् दक्षिणा इव अस्माभिः समर्प्यते कृपया तदेव प्रार्थये। अत्र अस्माकं द्वैतवेदान्त अध्यक्षान् प्रार्थये, नारायणाचार्यान् उमेशभट्टानां सम्माननार्थम्। ह्यः दत्तं अधुना अस्माकं द्वैतवेदान्त अध्यक्षाः विभागाध्यक्षाः तेभ्यः सम्माननम्। अधुना शान्तिपाठः भवति। हरिः ओम्। सहना भवतु, सहनौ भुनक्तु, सह वीर्यं करवावहै, तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्तिः। हरिः ओम्। धन्यवादाः। श्वः प्रातः 8:00 कक्षा प्रारप्स्यते। अधुना एतेषां कक्षा समाप्ता। श्वः श्रीरामभट्टाः आगमिष्यन्ति वाराणसीतः। कृपया सर्वे आगच्छन्तु। धन्यवादाः।